नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। नमो नमः। संस्कृत भारती जयपुर प्रान्तस्य सत्कथा मंदाकिनी कार्यक्रमे अद्य चतुर्दशतमः प्रवाहः। अत्र भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। अद्यत्वे दूरदर्शने महाभारतस्य प्रसारणं प्रचलति। इदमिदानीम् एव अहमपि महाभारतधारावाहिकं दृष्टवान्। इतः पूर्वं रामायणस्यापि प्रसारणं सञ्जातम्। एतद् महाकाव्यद्वयम् उपजीव्यकाव्यरूपेण प्रसिद्धं वर्तते, यदाधृत्य संस्कृतसाहित्ये नैकानि महाकाव्यानि रचितानि। महत्वाद् भारवत्वाच्च महाभारतमुच्यते इति महाभारत विषये प्रसिद्धमस्ति। शतसाहस्री संहिता अपि उच्यते। अस्माकम् अद्यतन कथा महाभारताधृता एव वर्तते। कथायाः शीर्षकमस्ति धर्मः प्रतिज्ञा च। महाभारत विषये उच्यते यदिहास्ति तदन्यत्र यन्नेहास्ति न तत्क्वचित्। अर्थात महाभारते यदस्ति तदेव सर्वत्र प्राप्यते। यत् महाभारते नास्ति सः कुत्रापि तत्कुत्रापि नास्ति। अद्यतन कथा महाभारताधृता अस्ति धर्मः प्रतिज्ञा च। यतो धर्मस्ततो जयः इति महाभारतस्य प्रमुखः सिद्धान्तः अस्ति। महाभारतम् इत्युक्ते संपूर्ण भारतस्य युद्धः, महाभारतस्य युद्धः। केवलं कौरवपाण्डवयोर्युद्धः न, तथापि महाभारतस्य प्रधान रसः शान्तरसः। यतो धर्मस्ततो जयः। भगवान् वेदव्यासः स्वयं वदति ऊर्ध्वबाहुर्विरोम्यैष न च कश्चित् शृणोति मे धर्मात् अर्थश्च कामश्च स किमर्थं न सेव्यते। महाभारतस्य मूलतत्वं धर्मः। पुनश्च महाभारते प्रतिज्ञानामपि महती परंपरा दृश्यते। भीष्मस्य प्रतिज्ञा, भीष्म प्रतिज्ञा, भीमस्य प्रतिज्ञा, द्रौपद्याः प्रतिज्ञा, प्रतिज्ञा परंपरा दृश्यते। प्रतिज्ञानां परिपालनं युद्ध माध्यमेन। अत्र भीष्मार्जुनयोर् युद्धवर्णनं, कर्णार्जुनयोर्द्वन्द्वः, भीम दुर्योधनयोर् द्वन्द्वः इति एवं महाभारते पश्यामश्चेत् धर्मः प्रतिज्ञा च प्रतिपदं दृश्यते। श्रीमद्भगवद्गीता या हि नवनीत रूपा वर्तते। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन इति संदेशः
यस्याः गीतायाः प्राप्यते सा गीतापि महाभारताङ्गभूता एव वर्तते। महाभारतस्य विषये चर्चां कुर्मः तर्हि न जाने कति कथाः, कति व्याख्यानानि, कीदृशाः विचित्राः प्रसंगाः। किन्तु यदि अहम एवं वदामि यत् महाभारत युद्धे कदाचित् तादृशः अवसरः समुत्पन्नः यत् गाण्डीवधारी पार्थः अर्जुनः युधिष्ठिरस्य वधं कर्तुं तत्परः अभवत्। युधिष्ठिरः मध्ये युद्धं वनगमन तत्परः संजातः। अर्जुनः आत्महत्यां कर्तुं तत्परः संजातः। तर्हि भवतां सर्वेषाम् आश्चर्यं भवेत्। महाभारतस्य कर्णपर्वणि एतादृशी एव कथा प्राप्यते। गते भीष्मे हते द्रोणे कर्णः सेनापतिः कृतः, दुर्योधनेन वै युद्धे असौ तदानीन्तना कथा। यदा भीष्म पितामहः शरशय्यां प्राप्तः, द्रोणाचार्यस्य वधः संजातः, तदानीं कर्णः सेनापतिः संजातः। यदा भीष्म पितामहः कौरवसेनायाः सेनापतिः आसीत्, तदानीं तु कर्णेन युद्धस्य अवसरः एव न लब्धः। द्रोणाचार्य समये युद्धस्य अवसरस्तु लब्धः, किन्तु तस्य तथा प्रभावः नावलोकितः। किन्तु यदा स्वयं कर्णः सेनापतिः संजातः, तदानीं तस्य पराक्रमः चरमोत्कर्षं प्राप्तवान्। स्वयं सेनापतिर्भूत्वा लब्ध्वा शल्यं सुसारथिं कर्णो भास्करपुत्रोऽयं रणे व्यचरन् निरंकुशः। सेनापतिः कर्णः यदा स्वगुरुणा परशुरामेण प्रदत्तं विजयनामकं धनुः स्वीकृत्य संग्रामार्थं चलितः, तदानीं तस्य पराक्रमः दर्शनीयः आसीत्। पाण्डवपक्षीयाः वीराः कर्णेन व्याकुलीकृताः। यः कोऽपि कर्णस्य समक्षम् आगच्छति स तस्मात् पराभवमेव प्राप्नोति स्म। नकुलः, सहदेवः, युधिष्ठिरः यदा कर्णस्य युधिष्ठिरेण सह युद्धः संजातः, तदानीं कर्णेन तीक्ष्णशरैः तादृशाः प्रहाराः कृताः यद् युधिष्ठिरः अतीव व्रणितः। तेन सह कटु वचोभिः व्याकुलीकृतः। अर्जुनः अन्यैः वीरैः सह युद्धे व्यस्तः भवति। भीमसेनः कदाचित् कर्णस्य सामुख्यं विदधाति।
पुनः अश्वत्थामा अर्जुनेन सह युद्धं करोति। अर्जुनः यदा तस्य उपरि तीक्ष्णं प्रहारं करोति तदानीम् अश्वत्थामा कर्णस्य दलं प्रविशति। इदानीम् अर्जुनः यदा कर्णस्य सामुख्यं प्राप्नोति, यदा द्वयोः मध्ये युद्धस्य संभावना दृश्यते, इदानीं द्वयोर्मध्ये युद्धः भविष्यति, तादृशी स्थितिः समागता। ततः पूर्वं नकुलसहदेवाभ्यां व्रणितः युधिष्ठिरः विश्रामार्थम् उपचारार्थं च शिबिरं प्रापितः आसीत्। यदा अर्जुनेन भीमसेनद्वारा एतद् ज्ञातं यद् महात्मा युधिष्ठिरः अतीव व्रणितः अस्ति, सः कर्णेन तिरस्कृतः, तदानीं तस्य क्रोधस्तु सञ्जातः। किन्तु भगवतः श्रीकृष्णस्य मनसि एवम् आसीत् यत् यावत् भीमसेनः युद्धे स्थिरः अस्ति तावत् शिबिरं गत्वा व्रणितस्य युधिष्ठिरस्य समाचारान् एकवारं ज्ञास्यामः। अतः भगवान् श्रीकृष्णः अर्जुनम् उद्दिश्य वदति, हे पार्थ, इदानीं भवता कर्णेन सह युद्धः न करणीयः। पूर्वं शिबिरं गत्वा महाराजो युधिष्ठिरः द्रष्टव्यः एकवारं, स व्रणितः अस्ति। श्रीकृष्णस्य मनसि एवम् आसीत् यत् कर्णः एकवारं श्रान्तः भवेत्, अर्जुनः कञ्चित् विश्रामं प्राप्नुयात्, ततः परम् उभयोर्मध्ये युद्धः भवेदिति। भगवतः श्रीकृष्णस्य आज्ञानुसारं गाण्डीवधारी अर्जुनः शिबिरं प्रति प्रस्थितः। तत्र युधिष्ठिरः अतीव श्रान्तः, व्रणितः, व्याकुलः च आसीत्। यदा सः दृष्टवान् यद् भगवान् कृष्णः अर्जुनश्च आगतौ, तर्हि सः चिन्तितवान् यत् निश्चयेन अद्य महासंग्रामे गाण्डीवधारिणा अर्जुनेन भगवतः श्रीकृष्णस्य कृपया कर्णस्य वधः कृतः इति। तस्य मनसि आनन्दपारावारः समुत्पन्नः। स वदति, हे देवकी नंदन, अभिनंदनं भवतः। हे धनंजय, स्वागतं भवतः। अद्य भवन्तौ स्वपराक्रमेण युद्धे तस्य क्रूरस्य कर्णस्य वधं कृतवन्तौ इति हर्षस्य विषयः। शुभकामनाः भवतोः कृते। स सूतपुत्रः युद्धे शरैः पुनश्च कटुवचोभिः माम् अत्यन्तं पीडितवान् आसीत्। स मम अपमाननं कृतवान्। इतः पूर्वं कदापि युद्धे
न भीष्मात् न द्रोणात् न कृपाचार्यात् मया तादृशः अपमानः प्राप्तः, यादृशः अपमानः अनेन सूतपुत्रेण कृतः। अतः तस्य क्रूरस्य कर्णस्य वधेन अहम् अतीव प्रसन्नः अस्मि। एतत् श्रुत्वा गाण्डीवधारी अर्जुनः संकोचपूर्वकम् उक्तवान्, हे धर्मराज, अहं संशप्तकानां संहारं करोमि स्म, तदानीमेव प्रसंगवशात् कर्णेन सह मम युद्धः समुत्पन्नः, तस्य सैनिकाः मया मारिताः, किन्तु यदा ज्ञातं यद् भवान् व्रणितः अस्ति, तेनैव सूतपुत्रेण भवान् व्रणितः कृतः, एतद् ज्ञात्वा अग्रजस्य भीमस्य आदेशानुसारम् अहं भवतः समाचारान् ज्ञातुम् अत्र आगतः। इदानीं भवान् स्वस्थः अस्ति, इतः परम् अहं गत्वा तस्य दुष्टस्य कर्णस्य वधम् अवश्यं करिष्यामि। यदा युधिष्ठिरः ज्ञातवान् यदर्जुनः तस्य सूतपुत्रस्य कर्णस्य वधं न कृतवान्, तदानीं स अतीव दुःखितः क्रोधान्धश्च सञ्जातः। स वदति, हे पार्थ, धिक् तव पौरुषम्, अहं न जानामि स्म यद् भवान् कर्णाद् भीतः अस्ति। अरे पार्थ, अग्निना प्रदत्तः भवतः दिव्यरथः अस्ति, तस्मिन् रथे वानर युक्तं ध्वजम् अस्ति। भवतः पार्श्वे विश्व प्रसिद्धं गांडीवं धनुः अस्ति। स्वयं भगवान श्री कृष्णः भवतः सारथिः। हे तेषां सर्वेषां दिव्य पदार्थानां संयोगः त्वयि वर्तते। तदानीमपि भवान् कर्णाद् भीतः सन् युद्धात् पलायनं कृत्वा अत्र शिबिरम् आगत्य निलीनः। धिक् तव पौरुषम्, धिक् गांडीवम्। हे पार्थ, यदा भवतः जन्म संजातम् आसीत् तदा शतशृंग पर्वते एषा आकाशवाणी संजाता आसीत् यद् हे कुंती, यदा भवतः जन्म संजातं तस्य सप्तमे एव दिने आकाशवाणी संजाता। बहवः तपस्विनः एताम् आकाशवाणीं श्रुतवन्तः यद् हे कुंती, यथा अदितेः गर्भात् विष्णुः जन्म प्राप्य सर्वेषां दानवानां संहारं कृतवान्, तथैव तव गर्भतः एतस्य महात्मनः जन्म संजातम्। एषः सर्वेषां शत्रूणां विनाशं करिष्यति। एषः कस्मादपि पराजितो न भविष्यति। अहं भावये
इदानीं देवाः अपि मिथ्याभाषणं कुर्वन्ति। सा आकाशवाणी अद्य सत्या न संजाता। अरे पार्थ, पुरा द्वैतवने त्वया एव सत्य प्रतिज्ञा कृता आसीत् यदहम एकाकी एव रणे कर्णस्य वधं करिष्यामि इति। किं सा प्रतिज्ञा भवता विस्मारिता? अतीव दुःखस्य विषयः अस्ति यदस्माकं सेना कर्णेन व्याकुलीक्रियते। वयं सर्वे कष्टापन्नाः स्मः। अहं व्रणितः अस्मि। कर्णेन मम तादृशः अपमानः कृतः। यादृशः अपमानः कस्यचित् बन्धुहीनस्य असमर्थस्य पुरुषस्य एव भवितुं शक्नोति। स कर्णः भवन्तं तृणसमानमपि न मन्यमानः मया सह तादृशं व्यवहारं कृतवान्। एतादृश्यां स्थितौ अपि भवान् युद्धं त्यक्त्वा अत्र शिबिरम् आगतः। धिक् धिक्। अरे भवतः साहसं नास्ति तर्हि एतद् गाण्डीवं भवान् अन्यस्मै ददातु। यः भवदपेक्षया अधिकः वीरः स्यात्, यः युद्धं कृत्वा कर्णस्य वधं कुर्यात्, तादृशाय वीराय नृपाय भवतः गाण्डीवं ददातु। हे धनंजय, धिक् तव पौरुषम, धिक् तव गाण्डीवम, त्यज गाण्डीवम। एतत् श्रुत्वा अर्जुनः क्रोधपरवशः सञ्जातः। स झटिति खड्गं गृहीतवान्। अकस्मात् अर्जुनस्य एतादृशं व्यवहारं दृष्ट्वा भगवान् श्रीकृष्णः चिन्तितवान् किमपि विशिष्टमस्ति इति। स अर्जुनं पृष्टवान्, हे पार्थ, किमेतत्? किमर्थं खड्गं गृहीतवान्? अत्र तु तादृशः कोऽपि न दृश्यते। यः भवतः वध्यो भवेत्, कस्य वधं करिष्यते? किमर्थं खड्गं गृहीतवान्? किमर्थं क्रोधान्धः सञ्जातः? तदानीम् अर्जुनः कथितवान्, हे जनार्दन, मया पूर्वं गुप्तरूपेण एका सत्य प्रतिज्ञा कृता आसीत् यद् यः कोऽपि मां वदिष्यति यद् भवान् गाण्डीवं धनुः अन्यस्मै ददातु, गाण्डीव धनुः त्यजतु, अहं तस्य वधं करिष्यामि इति। एषा मया सत्य प्रतिज्ञा कृता आसीत्। और भवतः समक्षमेव महाराजः युधिष्ठिरः उक्तवान् यद् भवतः गाण्डीवम् अन्यस्मै ददातु। अतः इदानीं प्रतिज्ञानुसारम् अहम् अनेन खड्गेन महाराजस्य युधिष्ठिरस्य
वधम करिष्यामि। यद्यपि एषः मम पूज्यः वर्तते, किन्तु केशव मम प्रतिज्ञा मिथ्या भवितुं नार्हति। अहम् अवश्यमेव प्रतिज्ञापालनं करिष्यामि। यद्यपि महाराजस्य युधिष्ठिरस्य वधं कृत्वा अहमपि जीवितुं न शक्नोमि, किन्तु किं करोमि? हे केशव, अहं किंकर्तव्य विमूढ़ः अस्मि। भवानेव मम मार्गदर्शनं करोतु इति। श्रीकृष्णस्तु सर्वेषां हृदयानां मनोभावान् जानन्ति। ते उक्तवान्, हे पार्थ, एतादृशस्य धर्मपरायणस्य अग्रजस्य वधः उचितः अस्ति वा? एषः विषयः। भवान् तस्य तत्त्वं सम्यक् न जानाति। एवं प्रतीयते सेविताः। तत्त्वं भवान् न जानाति। धर्मस्य स्वरूपम् अतीव सूक्ष्मं वर्तते। कदाचित् सत्यस्य परिणामः असत् भवति, कदाचित् असत्यस्यापि परिणामः सत् भवति। तर्हि तत्र धर्मस्य निर्णयः कथं करणीयः? यदि अत्र भीष्मपितामहः अभविष्यत्, यदि अत्र भवतः माता कुन्ती अभविष्यत्, यदि द्रोणाचार्यः अभविष्यत्, तर्हि ते धर्मतत्त्वोपदेशं कर्तुं, किन्तु इदानीं ममैव कर्तव्यमस्ति यद् भवतः कृते धर्मस्य सूक्ष्मस्वरूपं निरूपयामि इति। एतस्मिन् विषये आख्यानद्वयं श्रावयामि। पुरा बलाहक नाम एकः व्याधः आसीत्। तस्य कार्यमेव एतदासीत्। स मृगान् मारयति स्म, स्वपरिवार पालनार्थं च गृहं प्रति आनयति स्म। एवं हिंसात्मक व्यापारेण एव तस्य परिवारः प्रचलति स्म। स तु अधिकं धर्मादि विषये किमपि न जानाति स्म। सर्वदा हिंसायुक्तं कर्म आचरति स्म। किन्तु हिंसा करणीया इति विचार्य न करोति स्म। सहज भावेन परिवारस्य योगक्षेम वहनीयम् इति विचार्य स्वसहजं कर्म आचरति स्म। एकवारं यदा सः मृगयार्थं गच्छति, तदानीम् एकः अन्धः पशुः, अतीव हिंसकः पशुः, तेन अकारणमेव न जाने कति पशवः मारिताः, सः तेन दृष्टः। तद्दिने अन्यः कोऽपि पशुः तेन न प्राप्तः आसीत्। अतः तम अन्धमपि पशुं स स्वबाणप्रहारेण मारितवान्।
यदा सः अंधः हिंस्रः पशुः मृतः तदानीमेव आकाशवाणीतः पुष्पवृष्टिः समारब्धा। देवाः पुष्पवृष्टिं कृतवन्तः। तस्य कृते स्वर्गयानम् आगतम्। स साक्षात् स्वर्गं गतवान्। अनन्तरं तथ्यम् उद्घाटितं यत् एषः हिंस्रः पशुः आसीत्, ब्रह्मणा एव एषः अन्धः कृतः आसीत्। अस्य वधेन तेन व्याधेन पाप प्राप्तिः न कृता, अपितु पुण्यार्जनं तस्य संजातम्। अतः तेन स्वर्गः प्राप्तः। पश्यतु इदानीं हिंसात्मकं कर्म, किंतु परिणामः स्वर्गः। अपरम् आख्यानं मिलति, कौशिकनामा ब्राह्मणः कश्चिदासीत्। स अधिकः विद्वान् तु नासीत्, किन्तु तस्य एकं व्रतम् आसीत्, यदहं कदापि असत्यं न वदामि, सर्वदा सत्यं वदामि। अनेन कारणेन एव सः सत्यवादी कौशिकः इति नाम्ना प्रसिद्धः आसीत्। एकदा सः स्वस्थाने तपोरतः आसीत्। तदानीमेव केचित् श्रेष्ठिनः दस्युभयात् तस्य आश्रमस्य निकटे क्वचित् निलीनाः। तदानीमेव ते दस्यवः आगताः। ते आगत्य प्रणामं कृत्वा उक्तवन्तः, हे कौशिक मुने, भवान् सत्यवादी अस्ति, सत्यं वदतु। ते श्रेष्ठिनः कुत्र निलीनाः सन्ति? तदानीं स चिन्तितवान्, अहं तु सत्यवादी अस्मि, मया तु सत्यमेव वक्तव्यम्। अतः सः संकेतं कृत्वा वदति, तत्र यत्र घना वृक्षावलिः अस्ति ते तत्र सन्ति, तत्र गताः। तदानीं ते दस्यवः गत्वा तान् लुण्ठितवन्तः, पुनश्च मारितवन्तः। तत्पापफलेन स सत्यवादी कौशिकः घोर नरकं गतः। यतो हि धर्मः हिंसायुक्तः न भवति। अहिंसा परमो धर्मः यदुच्यते तद्धर्मस्य मूलम्। प्राणिनां हिंसा यथा न भवेत् तथा प्रयासः भवेत्। प्राणिनां हिंसा यत्र संभाव्यते तत्र असत्य कथनमपि कृतं चेत् स धर्मः एव। एतद् आख्यानद्वयं श्रावयित्वा भगवान् श्रीकृष्णः उक्तवान्, अतः वदामि अर्जुन, कदाचित् असत्य कथनेनापि स्वर्गः प्राप्यते, अथवा कस्यचित् प्राणरक्षा भवति चेत् तत् कर्म धर्माय भवति। कदाचित् सत्य कथनेनापि प्राणिहिंसा कारणतः घोर नरक प्राप्तिः। भवांस्तु विवेकशीलः, किं भवान् विचारयितुं न शक्नोति यत् कदाचित् अज्ञः बालः एव
भवान एकां प्रतिज्ञां कृतवान् यदि यह मां गांडीवं त्यक्तुं वदिष्यति तस्य वधं करिष्यामि। इदानीं तत् प्रतिज्ञा कारणेन स्वधर्मज्ञस्य धर्मराजस्य पूजनीयस्य युधिष्ठिरस्य वधं करिष्यति इत्युक्ते भवान् धर्मस्य मर्म न जानाति, धर्मस्य वास्तविकं स्वरूपं भवता ज्ञातव्यम्। एतत् श्रुत्वा धर्मभीरुः अर्जुनः अतीव किंकर्तव्य विमूढ़ः सञ्जातः। धर्मः प्रतिज्ञा च इत्यनयोर मध्ये तस्य मनः भ्रमति। स वदति, हे केशव, भवान् एव मम मार्गदर्शनं करोतु। भगवान् श्रीकृष्णः वदति, अहं भवतः कृते तादृशम् उपायं प्रस्तौमि येन भवतः प्रतिज्ञापालनमपि भविष्यति, मिथ्याभाषण दोषः भवतः कृते न भविष्यति, पुनश्च धर्मराजस्य युधिष्ठिरस्य वधः अपि न भविष्यति। अर्जुनः पृच्छति, हे केशव, तादृशः उपायः अस्ति वा? भगवान् श्रीकृष्णः वदति, श्रुति वचनमस्ति, शास्त्रेषु कथितमस्ति, ये अस्माकं सम्माननीयाः जनाः भवन्ति, सम्मानयोग्याः गुरुजनाः भवन्ति, ये भवच्छब्दवाच्याः भवन्ति, तेषां कृते यस्य कृते सर्वदा भवान् इति कृत्वा वयं वदामः, तस्य कृते त्वं, तू इति अपमानजनकस्य पदस्य व्यवहारं यदि वयं कुर्मः, तर्हि तेषां ज्येष्ठानां सम्माननीयानां गुरुजनानां वधः एव इति एवं श्रुतिः वदति। भवान् सर्वदा युधिष्ठिरस्य सम्माननं करोति। भवन्तः सर्वे भ्रातरः, भवन्तः एव न, अन्येपि संसारस्य श्रेष्ठाः शूरवीराः, वृद्धाः अपि, ऋषयः मुनयः सर्वे युधिष्ठिरस्य सम्माननं कुर्वन्ति। सर्वदा भवन्तः भवान् भवान् इति कृत्वा संबोधनं कुर्वन्ति, तर्हि अद्य अंशमात्रेण भवान् युधिष्ठिरस्य अपमाननं करोतु, त्वम् इति उक्त्वा संबोधनं करोतु। अनेन एव युधिष्ठिरस्य वधः सञ्जातः इति। धर्मात्मा युधिष्ठिरः अपि एतादृशं प्रयोगं श्रुत्वा नूनं मम वधः कृतः अर्जुनेन इति एव चिन्तयिष्यति। पुनः अनन्तरं भवान् क्षमायाचनां करोतु। धर्मात्मा युधिष्ठिरः क्षमादानं करिष्यति। भगवतः श्रीकृष्णस्य उपदेशानुसारम् अर्जुनः युधिष्ठिरम् उद्दिश्य वदति, अरे युधिष्ठिर, त्वं माम् उपालम्भसे, त्वं तूष्णीं तिष्ठ,
त्वं केनाधिकारेण मम निंदनं कुरुषे करोषि। भवान त्वं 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 का पुरुषः, त्वं रणात् पलायितः, त्वं राजा भवितुं योग्यः न। यदि भीमसेनः मम निंदनं कुर्यात् तर्हि समीचीनं, यतो हि सः युद्धे शूरवीरैः सह युद्धं कुर्वन् अस्ति। त्वं मा वद, त्वं तूष्णीं तिष्ठ। धर्मभीरुः अर्जुनः एवं अपशब्द प्रयोगं तु कृतवान्, अपमानजनकं व्यवहारं तु कृतवान्, किन्तु एतादृशं व्यवहारं कृत्वा स अतीव दुःखितः संजातः, क्षुब्धः संजातः। स विचारितवान्, अहं धर्मराजस्य युधिष्ठिरस्य कृते तादृश शब्दानां प्रयोगं कृतवान्। धिक् माम्, इदानीमहं जीवितुं न इच्छामि इति विचार्य सः पुनरपि खड्गं गृहीतवान्। भगवान् श्रीकृष्णः पृष्टवान्, हे अर्जुन, पुनः किमर्थं खड्गं गृहीतवान् अस्ति? इदानीं तु भवतः प्रतिज्ञापालनं सञ्जातम्। अर्जुनः वदति, हे केशव, मया धर्मराजेन सह अतीव निंदनीयः व्यवहारः कृतः। यस्य सर्वदा सम्मानः कृतः तस्य कृते तादृंशि लघुवचनानि मया कथितानि। इदानीमहं जीवितुं न इच्छामि, अतः अनेन खड्गेन एव अहम् आत्मवधं करिष्यामि, आत्महत्यां करिष्यामि। भगवान् श्रीकृष्णः उक्तवान्, हे अर्जुन, क्षणं तिष्ठतु। यथा पूर्वस्यां परिस्थितौ मया उपायः उक्तः आसीत्, तादृशमेव शास्त्रसम्मतम् उपायं वदिष्यामि। शृणोतु, शास्त्रेषु कथितमस्ति यत् यः आत्मप्रशंसां करोति स वस्तुतः आत्मवधमेव करोति। आत्मप्रशंसा नाम आत्महत्या। अतएव श्रेष्ठाः पुरुषाः आत्मप्रशंसां न कुर्वन्ति। इदानीम् एष एव उपायः त्वया आश्रयणीयः। भवान् आत्मप्रशंसां करोतु, स्वगुणान् ख्यापयतु। अर्जुनः भगवतः श्रीकृष्णस्य अभिवन्दनं कृत्वा उक्तवान्, हे केशव, आत्मप्रशंसा तु मह्यं न रोचते, किन्तु एषा आत्मप्रशंसा नास्ति।
अहम गांडीवधारी अर्जुनः संसारस्य श्रेष्ठः धनुर्धरः अस्मि। केवलं महादेवः शिवः एव युद्धे मम सामुख्यं सोढुं शक्नोति। साक्षात् शिवः अपि मम वीरतायाः अनुमोदनं कृतवान्। अहं साक्षात् शिवेन सह युद्धं कृतवान्, तस्मात् पाशुपतास्त्रं प्राप्तवान्। तादृशः वीरः अस्मि, अतः मम कृते आत्मप्रशंसायाः का आवश्यकता अस्ति। युद्धे अहम् एकाकी एव संसारस्य सर्वान् शूरवीरान् मारयितुं शक्नोमि, हन्तुं शक्नोमि। युद्धे मम समक्षं कोऽपि स्थिरो भवितुं न शक्नोति। एषा आत्मप्रशंसा नास्ति, एषा वास्तविकता अस्ति। तस्य कर्णस्यापि वधम् अहमद्य एव करिष्यामि। मादृशः वीरः संसारे अपरः नास्ति नास्ति नास्ति। अतः अहं किम् आत्मप्रशंसां कुर्याम्, अन्ये मम प्रशंसां कुर्वन्ति। एतत् सर्वमुक्त्वा पुनः अर्जुनः किंचित दुःखितः सञ्जातः। तदानीमेव भगवान् श्रीकृष्णः उक्तवान्, इदानीं भवतः अपमानजनक वचनेन त्वमिति कथनेन युधिष्ठिरस्य वधः सञ्जातः। स्व आत्मप्रशंसा कारणेन भवतः अपि वधः सञ्जातः। अतः इदानीं कार्यद्वयमपि सञ्जातम्। अत्रान्तरे धर्मराजः युधिष्ठिरः स्वपर्यंके स्थितः। स पूर्वतः एव कर्णवचोभिः तस्य शरैश्च पीडितः आसीत्। पुनश्च यदा भगवतः श्रीकृष्णस्य समक्षमेव अनुजेन अर्जुनेन तादृशः अपमानः कृतः, तेन सः अतीव व्याकुलः सञ्जातः। सः वदति, इदानीमहं जीवितुं न इच्छामि, धिग् एतादृशं जीवनम्। स वदति, हे अर्जुन, हे पार्थ, मम कारणेनैव भवन्तः सर्वे संकटापन्नाः। अहम् अलसः अस्मि, अहं कापुरुषः अस्मि, अहम् अतीव क्रोधी अस्मि। क्रोधान्धः सन् यद् न वक्तव्यं तद् मया कथितम्। अतः इदानीमहं वनं गच्छामि। भीमसेनः एव राजा भवितुं योग्यः। इदानीं मम वनगमनानन्तरं भीमो राजा भवेत्। भवन्तः सर्वे भ्रातरः सुखिनः सन्तु, सुखपूर्वकं निवसन्तु। इदानीमहं वनं गच्छामि इति। एतद् दृष्ट्वा पुनः भगवान् श्रीकृष्णः
युधिष्ठिरस्य चरणौ गृहीत्वा उक्तवान्, हे धर्मराज, अहं क्षन्तव्यः। मम कथनानुसारमेव अर्जुनेन एतत् सर्वम् आचरितमासीत्। अनेन प्रतिज्ञा कृता आसीत् यत् यः कोऽपि मां गाण्डीवं त्यक्तुं वदिष्यति अहं तस्य वधं करिष्यामि। अतएव मम कथनानुसारं त्वमिति कथित्वा अनेन भवतः अपमानः कृतः। पुनः एष स्वयं आत्मवधं कर्तुमुद्युक्तः आसीत्। अतएव मम कथनानुसारम् अनेन आत्मप्रशंसा कृता। इदानीं यदि भवान् वनं गच्छति तर्हि वयं कस्य कृते युद्धं करिष्यामः? भवान् एव अस्माकं राजा अस्ति। एतत् श्रुत्वा युधिष्ठिरः प्रसन्नः सञ्जातः। स कृष्णस्य आलिङ्गनं कृतवान्। पुनः उक्तवान्, हे केशव, वयं भवता एव सनाथाः स्मः। भवता एतद् रहस्यम् उद्घाटितम्। अतएव वयं रक्षिताः। अनन्तरं श्रीकृष्णः अर्जुनं वदति, इदानीं भवान् स्वाग्रजं परितोषयतु। अर्जुनः युधिष्ठिरस्य चरणयोः पतति, क्षमां याचते। हे धर्मराज, मया भवतः अपमानः कृतः। अहं क्षन्तव्यः। अहं तु भवतः दासः अस्मि। मम सर्वं बलं, मम गाण्डीवं, मम सम्पूर्णं जीवनं भवतः कृते अस्ति। प्रसीदतु भवान् मयि। अहं जानामि स कर्णः कीदृशः क्रूरः अस्ति। भवतः मनःस्थितिम् अहं ज्ञातवान् अस्मि। भवान् प्रसीदतु। आशीर्वादं मह्यं वितरतु। पुनश्च अहं कर्णस्य वधं करिष्यामि। न केवलं कर्णस्य, अपि तु भवतः सर्वेषां शत्रूणां विनाशं विधास्यामि। अर्जुनस्य नेत्राभ्याम् अश्रूणि पतन्ति स्म। तदानीं युधिष्ठिरः अपि भावुकः सञ्जातः। परस्परम् आलिङ्गनं कृतवन्तौ। बहुकालपर्यन्तं द्वावपि आलिङ्गनबद्धौ एव अश्रूणि पातितवन्तौ। अनन्तरम् उभयोः यदा भावशुद्धिः सञ्जाता तदानीं युधिष्ठिरः उक्तवान्, हे अर्जुन, भवान् मम बहु सम्माननं कृतवान् अस्ति। मम आशीर्वादः अस्ति। भवतः सर्वत्र जयः अस्तु। भवतः यशः संपूर्ण संसारे प्रसृतं भवेत्। अर्जुनः अपि पुनः पुनः अग्रजस्य चरणौ गृह्णाति, आलिङ्गनं करोति। युधिष्ठिरः अपि तस्य शिरः जिघ्रति। पुनश्च बहुविधम् आशीर्वादं दत्वा युधिष्ठिरः उक्तवान्, हे पार्थ, इदानीं विलम्बः न करणीयः। इदानीं यदि भवता कर्णस्य वधः न क्रियते तर्हि अहम् एतत् जीवनं न धरामि। अर्जुनः वदति, हे महाराज,
भगवतः श्रीकृष्णस्य कृपया अस्माकं कृते किमपि असंभवं नास्ति। अद्येषा मम सत्यप्रतिज्ञा अस्ति यदहं कर्णस्य वधं कृत्वा एव स्वकवचम् अवतारयिष्यामि। इत्येवं धर्मः प्रतिज्ञा च इत्यनयोर् मध्ये धर्मस्य सूक्ष्मतत्त्वस्य व्याख्या भगवता श्रीकृष्णेन कृता। तदनुसारं युधिष्ठिरस्य प्राणः अपि रक्षिताः, अर्जुनस्य प्राणः अपि रक्षिताः। धर्मपूर्वकं प्रतिज्ञायाः पालनमपि सञ्जातम्। अनन्तरं सर्वे जानन्ति एव अर्जुनेन कर्णस्य वधः कृतः। सर्वे शत्रवः पराजिताः। युधिष्ठिरश्च राजा भवति। एषा आसीत् महाभारताद्धृता कथा धर्मः प्रतिज्ञा च। अस्याः कथायाः का शिक्षा मिलति? प्रथमा शिक्षा, धर्मस्य पालनं सम्यक् विचार्य करणीयम्। द्वितीया शिक्षा, सम्यक् विचार्य एव प्रतिज्ञा करणीया। तृतीया शिक्षा, यदि सम्माननीयानां जनानां कृते त्वम् इति कृत्वा अपमानजनकं संबोधनं कुर्मः अथवा तेषां केनापि व्याजेन अपमाननं कुर्मः तर्हि तेषां वधः एव जायते। अतः कदापि तेषाम् अपमानः न करणीयः, ते सर्वदा सम्माननीयाः। चतुर्थी शिक्षा, आत्मप्रशंसा आत्मवधरूपा भवति। अतः कदापि आत्मप्रशंसा न करणीया। पंचमी शिक्षा, कृष्णसदृशाः धर्मोपदेशकाः तु सर्वदा न मिलन्ति, किन्तु येऽपि अस्माकं हितचिन्तकाः गुरुजनाः भवन्ति तेषाम् आज्ञा पालनीया। षष्ठी शिक्षा, क्षमायाचना कर्तव्या। यदि काचित् त्रुटिः सञ्जाता, यदि अपराधः सञ्जातः तर्हि झटिति क्षमायाचना करणीया। पुनश्च क्षमादानमपि करणीयम्। यदि कश्चित् क्षमां याचते तर्हि उदारहृदयपूर्वकं क्षमादानं करणीयम्। तस्मिन् युगेपि अस्याः कथायाः शिक्षां प्राप्य अस्माभिः एतादृशम् आचरणं करणीयम्। यतोहि यद्यद्याचरति श्रेष्ठः तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। सारांशतया एतदेव वदिष्यामि। यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।